गुरुर्विष्णु गुरुदेवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। ऐकारप्रकस्य युक्तः श्रीकारभूतप्रतिवादिनेभ्यः नमो नमः। शिवसिद्ध्यायुक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अथ स्वामाराज्यं हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यं प्रभवति। कनीयां सम्पांसुं तव चरणपङ्केरुभवं विरञ्चि सञ्चिन्वन् विरचयति लोकानविकलम्। वहत्येनं सौरिः कथमपि सहस्रेण शिरसां हरः संक्षुद्यैनं भजति वसितो दूढनलिनीम्। अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्या स्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलदौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति। पतन्यप्राणिभ्यः अभयवरदो दैवतगणः त्वमेकानैवासि प्रकटितवराभिश्च विनया। भयाद्रातुं दातुं फलमपि च वाञ्छासमधिकं शरण्ये लोकानां तव हि चरणावेव निपुणौ। हरिस्वामाराध्य प्रणतजनसौभाग्यजननीं पुराणारी भूत्वा पुररिपुमपि शोभमनयत्। स्मरोऽपि त्वां नत्वा रतिनयनलेह्येन वपुषा मुनीनामभ्यन्तः प्रभवति मोहाय महताम्। धनुपुष्पं मौर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलयमरुदायोधनरथः। तदाप्येकः सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गाते लब्ध्वा जगदिदमनङ्गो विजयते। प्रणक्ताचिदामा करिकलभकुम्भस्तनलता परिक्षीणा मध्ये परिणतशरच्चन्द्रवदना। धनुर्बाणापाशं शृणिमपि ददाना करतलैः पुरस्तादास्ताम्नः पुरमदितुराहो मूषिका। सुधा सिन्धोर्मध्ये सुरविटविवाटी परिवृते मणिद्वीपे नीपो पवनवति चिन्तामणिगृहे। शिवाकारे मञ्चे परमशिव पर्यन्तनिलयां भजन्ति त्वां धन्या कलिजन चिरानन्दलहरीम्। मणिमूलाधारे कमपि मणिपूरे हुतवहं स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि। मनोऽपि भ्रूमध्ये सकलमपि विद्वा पुरपदं सहस्रारे पद्मे सहरसि पद्या विहरसि। सुधाधारासारै चरणयुगणान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नाय महसः। अवाप्य स्वां भूमिं भुजगनिभमज्जुष्टवलयं स्वमात्मानं कृत्वा स्वशिशिकुलकुण्डे कुहरिणि।
चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोर्नवभिरविमूला प्रकृतिभिः चतुश्चत्वारिंशत् वसुदलकलाश्रात्रिवलया त्रिरेखाभिः सार्धं तव चरणकोणा परिणता स्वकीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रहृदयः यदा लोक्योत्सुक्या अमरललनायान्ति मनसा तपोभिर्दुष्पापा मभिगिरिशसायुज्य पदवीं नरं वर्षीयांसं नयनविरसं नर्मसुजडं तवापाङ्गालोके पतितमनुधावन्ति सतसः गलद्वेणीबन्धाः कुचकलसविस्रस्तसिजयाः हठात्कृच्छन्ताञ्चो विरलितगुणायुवतयः क्षितो